नमो नमः। मम नाम शुभश्रीनन्द। अहं केन्द्रीयसंस्कृतविश्वविद्यालयस्य श्रीसदाशिवपरिसरस्य शिक्षाशास्त्रविभागस्य द्वितीयवर्षीयछात्रा अस्मि। अद्य अहं योग तथा शारीरिकशिक्षा इति विषयम् आधारीकृत्य योगस्य स्वरूप अर्थ एवं अष्टाङ्गौ विषये किञ्चित् वच्मि। आदौ वयं जानीमः योगः किम्। योगः भवति ऐतिहासिकरूपेण इदं कथनं कठिनं वर्तते यत् सम्प्रत्य भारते योगविद्यायाः आविर्भावः जातः। योगस्य सामान्य अर्थः भवति मेलनं, योजनं, समाधिः, संयमः वा। संस्कृतव्याकरणे योगशब्दः विभिन्नधातुभिः सह आविर्भावः सन्ति, अर्थात् युजिर्योगे, युज् समाधौ, युज् संयमने इति। युजिर्योगे इति योगशब्दः निष्पन्नः, तथा केचन आचार्याः योगशब्दविषये कानिचन परिभाषानि दत्तवान्। आदौ वयं जानीमः योगस्य प्रणेताः पातञ्जलिमहोदयः वदन्ति योगः भवति चित्तवृत्तिनिरोधः तथा चित्तस्य एकाग्रता कारयति योगः। तत्परे जानीमः वेदान्तानुसारं जीवात्मनः परमात्मनयोः अनयोर्मेलनं भवति योगः। बौद्धानां मतानुसारं चित्तस्य एकाग्रता तथा कुशलचित्त एकाग्र भवति योगः। एवं गीतानुसारं समत्वं योगः अर्थात् कर्मसु कौशलम् इति योगः उच्यते। तत्परे जानीमः अष्टाङ्गयोगः। अष्टाङ्गयोगः इत्युक्ते यम, नियम, आसन, प्राणायाम, प्रत्याहार, धारणा, ध्यान, समाधि। आदौ यमः किं? यमः भवति अहिंसा, सत्यास्तेय, ब्रह्मचर्य, अपरिग्रह इति यमः। अर्थात् अहिंसा यमादि पञ्चकादीनां नाम्ना व्यवह्रियन्ते। अहिंसा भवति हिंसा न करणीयं, सत्यमिति सत्यवाक्वदनम्। आस्तेय भवति अहिंसा सर्वभूतानाम् अद्रोहः वर्तते। एवं ब्रह्मचर्य भवति जितेन्द्रिय इन्द्रियवशीकरणम्। अन्तिमे अपरिग्रह इति भौतिकविषयाणां परिहारः। तत्परि आयाति नियमः। नियमः किं? नियमः भवति शौच, सन्तोष, तपः, स्वाध्याय, ईश्वर प्रणिधानानि। शौच इति बाह्यशुद्धिः। सन्तोष यया प्राप्यते सा भवति सन्तुष्टिः। तप इति शोक, हर्ष, दुःख इत्यादि द्वन्द्वानां समाहारः। स्वाध्याय इत्युक्ते आध्यात्म तथा शास्त्रीयाणां ग्रन्थानाम् अध्ययनम्। एवं ईश्वरप्रणिधानम् इत्युक्ते ईश्वरं स्मरणं तथा चिन्तनं। तत्परे आयाति यम, नियम। तत्परे आयाति आसनं। स्थिरसुखमेव आसनम्, अर्थात् स्थिरेण दीर्घकाल यावत् सुखेन निष्पालनम् अर्थात् निष्पादनम् आसनम् इति कथ्यते। आसनं भवति कतिविधम् आसनानि सन्ति, अर्थात् पद्मासन, सिद्धासन, शीर्षासन इत्यादयः। तत्परे आगच्छति प्राणायामः। तस्मिन् सति श्वासप्रश्वासयोः तयोर्मध्ये गतिविच्छेदः इति प्राणायामः। अर्थात् बाह्यस्य वायु आचरणं भवति श्वासः एवं अन्तस्थवायुः निश्चलनं भवति प्रश्वासः। तयोर्मध्ये गतिविच्छेदः भवति प्राणायामः। तत्ते चतुर्विधः, अर्थात् पूरकः, रेचकः, बाह्यकुम्भकः, आभ्यन्तरकुम्भकः। पूरकः भवति गृहीतश्वासस्य अन्तर्निरोधः, रेचकः भवति अन्तर्गतश्वासस्य बहिर्निरोधः, तथा बाह्यकुम्भकः इत्युक्ते बाह्यनिरोधः वायुर्बहिरेव यावत् शक्यनिरोधः इति बाह्यकुम्भकः। एवं अन्तर्निरोधः वायुरन्तरेव यावत् शक्यनिरोधः भवति आभ्यन्तरकुम्भकः। तत्परे आयाति प्रत्याहारः। प्रत्याहारः इत्युक्ते स्वविषयसंयोगे चित्तस्य स्वानुकार इन्द्रियाणां प्रत्याहारः इति उच्यते। यमनियमादि पञ्चकादीनां बहिरङ्गानि इति साधनानि मन्यन्ते, परन्तु धारणध्यानसमाधि इति त्रय अङ्गम् अन्तरङ्गसाधनानि इति मन्यते। तत्परे आयाति धारणा। धारणा भवति द्वेषबन्धचित्तस्य धारणा हृत्कमले, नासिका अग्रे, भ्रूमध्ये, यत्र
कुत्रापि तथा अन्यत्र कस्मिंश्चित् निर्दिष्टस्थाने चित्तस्य एकाग्रता धारणा इति व्यवह्रियन्ते। तत्पर्यायते ध्यानः। ध्यानः किं? तत्र प्रत्येकतानता ध्यानमिति उच्यते, अर्थात् एकस्य एव वस्तुनि एकाग्रेण चेतसा चिन्तनं तत् लीनत्वं ध्यानमिति उच्यते। समाधिः। समाधिः किं? समाधिः भवति तदेवार्थं मात्र निस्पार्थं स्वरूपशून्यस्य इव समाधिः, अर्थात् सम्यक् अधीयते, एकाग्रे क्रियते, विक्षेपान् परित्यज्य मनः तत् स्वसमाधिधारणध्यानसाधयोः त्रयम् एतत् संयमम् इति उच्यते। एवमेव प्रकारेण अष्ट अङ्गयोगानां प्रतिदिनं करणीयं चेत् मनसः शारीरिक मानसिक तथा आध्यात्मिकचेतना वृद्धिः जायते। धन्यवादः।